शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्लोक। मुदाकरात्तमोदकम्। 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 सदा विमुक्तिसाधकम्। सदा विमुक्तिसाधकम्। सदा विमुक्तिसाधकम्। कलाधरावतंसकम्। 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 विलासिलोकरक्षकम्। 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 अनायकैकनायकम्। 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 विनाशिते भदैत्यकम्। विनाशिते बधैत्यकम्। विनाशिते बधैत्यकम्। नताशुभाशुनाशकम्। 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 नमामि तं विनायकम्। नमामि तं विनायकम्। नमामि तं विनायकम्। उत्तमं। नूपुर् भगिनी। मुदाकरात्तमोदकम्। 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 सदा विमुक्तिसाधकम्। सदा विमुक्तिसाधकम्। सदा विमुक्तिसाधकम्। कलाधरावतंसकम्। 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 विलासिलोकरक्षकम्। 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 अनायकैकनायकम्। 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 विनाशिते भदैत्यकम्। विनाशिते भदैत्यकम्। विनाशिते भदैत्यकम्। नताशुभाशुनाशकम्। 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 नमामि तं विनायकम्। नमामि तं विनायकम्। नमामि तं विनायकम्। उत्तमं भगिनि। श्री उमालक्ष्मी भगिनी, धन्यवादः। मुदाकरात्तमोदकं सदा विमुक्तिसाधकम्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकम्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकम्। कलाधरावतंसकं विलासिलोकरक्षकम्। कलाधरावतंसकं विलासिलोकरक्षकम्। कलाधरावतंसकं विलासिलोकरक्षकम्। अनायकैकनायकं विनाशिते भदैत्यकम्। अनायकैकनायकं विनाशिते दैत्यकम्। अनायकैकनायकं विनाशिते दैत्यकम्। नताशुभाशुनाशकं नमामि तं विनायकम्। नताशुभाशुनाशकं नमामि तं विनायकं। नताशुभाशुनाशकं नमामि तं विनायकम्। Bhagini, can I recite that line once again? नताशुभाशुनाशकं नमामि तं विनायकम्। आम्, उत्तमं भगिनि। मालती भगिनी। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतं सकं विलासिलोकरक्षकम्। मुदाकरात्मोदकं सदा विमुक्तिसाधकं कलाधरावतं सकं विलासिलोकरक्षकम्। मुदाकरात्मोदकं सदा विमुक्तिसाधकं कलाधरावतं सकं विलासिलोकरक्षकम्। अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। उत्तमं भगिनि। सुजाता भगिनी। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतं सकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतं सकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। बहु समीचीनं भगिनि। धन्यवादः। धन्यवादः। बीना राघवन् भगिनी। न तेतरातिभीकरं। न तेतरारिभीकरं। न तेतरारिभीकरं। न तेतराति। तरारि अपि। न ते भगिनि ते। न ते तराति भीकरं। नवोदितार्कभास्वरं। नवोदिताकभास्वरं। नवोदिताकर एकनिमिषं। नवोदितार्क नवोदितार्क भास्वरम्। आम्। नवोदितार्कभास्वरं। नवोदितार्कभास्वरं। नमत्सुरारिनिर्जरं। नमत्सुरारिनिर्जनं। नमत्सुरारिनिर्जनं। निर्जरं। निर्जरं। नमत्सुरारिनिर्जरं। नमत्सुरारिनिर्जरं। नताधिकापदुद्धरं। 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 सुरेश्वरं निधीश्वरं। सुरेश्वरं निधीश्वरं। सुरेश्वरं निधीश्वरं। गजेश्वरं गणेश्वरं। गजेश्वरं गणेश्वरं। गजेश्वरं गणेश्वरं। महेश्वरं तमाश्रये। महेश्वरं तमाश्रये। महेश्वरं तमाश्रये। परात्परं निरन्तरं। परात्परं निरन्तरं। परात्परं निरन्तरं। उत्तमं भगिनि। रमादेवी भगिनी। Thank you. धन्यवादः। न तेतरातिभीकरं। न ते तरातिभीकरम् न ते तरातिभीकरम्। नवोदितार्कभास्वरम्। नवोदितार्कभास्वरम् नवोदितार्कभास्वरम्। नमत्सुरारिनिर्जरम्। नमत्सुरारिनिर्जरम् नमत्सुरारिनिर्जरम्। नताधिकापदुद्धरम्। नताधिकापदुद्धरम् नताधिकापदुद्धरम्। सुरेश्वरं निधीश्वरम्। सुरेश्वरं निधीश्वरम् सुरेश्वरं निधीश्वरम्। गजेश्वरं गणेश्वरम्। गजेश्वरं गणेश्वरम् गजेश्वरं गणेश्वरम्। महेश्वरं तमाश्रये। महेश्वरं तमाश्रये महेश्वरं तमाश्रये। परात्परं निरन्तरम्। परात्परं निरन्तरम् परात्परं निरन्तरम्। उत्तमं भगिनि। हलो कविता भगिनी। न तेतरातिभीकरं नवोदितार्कभास्वरम्। न तेतरातिभीकरं नवोदितार्कभास्वरं न तेतरातिभीकरं नवोदितार्कभास्वरम्। नमत्सुरारिनिर्जरं नताधिकापदुद्धरम्। नमत्सुरारिनिर्जरं नताधिकापदुद्धरम्। नताधिकापदुत्तरम्। नमत्सुरारिनिर्जरं नताधिकापदुत्तरम्। सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरम्। सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरम्। सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरम्। महेश्वरं तमाश्रये परात्परं निरन्तरम्। महेश्वरं तमाश्रये परात्परं निरन्तरम्। महेश्वरं तमाश्रये परात्परं निरन्तरम्। उत्तमं भगिनि। श्लोक धन्यवादः। न तेतरातिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापदुद्धरम्। न तेतरातिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापदुद्धरम्। न तेतरातिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापदुद्धरम्। सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। उत्तमं। शरि। न तेतरातिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। आम्। न ते तरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनेजरं न ताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। श्रेष्ठं। लक्ष्मी भगिनी। समस्तलोकशङ्करं लोकशङ्करं नमस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं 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 दरेतरोदरं वरं तरेतरोदरं वरं तरेतरोदतं वरं दरेतरोदरं वरं तरेतरोदरं वरं वरे भवक्त्रमक्षरं वरे भवक्त्रमक्षरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं कृपाकरं क्षमाकरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मुदाकरं यशस्करं मुदाकरं यशस्करं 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 कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां मनस्कृतं नमस्कृतां मनस्कृतं नमस्कृतां मनस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरं नमस्करोमि पाश्वरं नमस्करोमि पाश्वरम्। आम्, उत्तमं भगिनी। श्रीलता भगिनी। समस्तलोकशङ्करं। धन्यवादः भगिनी। समस्तलोकशङ्करं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं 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 दरेतरोदरं वरं दरेतरोदरं वरं दरेतरोदरं वरं वरे भवक्त्रमक्षरं वरे भवक्त्रमक्षरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं कृपाकरं क्षमाकरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मुदाकरं यशस्करं मुदाकरं यशस्करं मनस्करं नमस्कृतां मनस्करं नमस्कृतां मनस्करं नमस्कृतां नमस्करोमि भास्वरं नमस्करोमि भास्वरं नमस्करोमि भास्वरम्। बहु समीचीनं भगिनी। उमा रामाराव भगिनी। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरं दरेतरोदरं वरं वरे भवक्त्रमक्षरं दरेतरोदरं वरं वरे भवक्त्रमक्षरम्। कृपाकरं क्षमाकरं मुदाकरं यशस्करम्। कृपाकरं क्षमाकरं मुदाकरं यशस्करम्। कृपाकरं क्षमाकरं मुदाकरं यशस्करम्। मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। उत्तमं भगिनी। Thank you, धन्यवादः। धन्यवादः। नुपुर् भगिनी। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्रमक्षरम्। Hello. One more time, Bhagini. Okay. समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्रमक्षरम्। कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। उत्तमं भगिनी। शिरीषा भगिनी। धन्यवादः। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरं। कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरम्। कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। बहु समीचीनं भगिनी। जयश्री भगिनी। आं, धन्यवादः। अकिञ्चनार्तिमार्जनम्। जयश्री भगिनी। अस्तु। श्री उमा भगिनी। अकिञ्चनार्तिमार्जनम्। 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 चिरन्तनोक्तिभाजनम्। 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 पुरारिपूर्वनन्दनम्। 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 सुरारिगर्वचर्वणम्। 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 प्रपञ्चनाशभीषणम्। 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 धनञ्जयादिभूषणम्। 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 कपोलदानवारणम्। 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 Can you say that again, Bhagini? कपोलदानवारणम्। भजे पुराणवारणम्। भजे पुराणवारणं भजे पुराणवारणम्। उत्तमं भगिनि। स्वरित। अकिञ्चनार्तिमार्जनम्। अकिञ्चनार्तिमार्जनम् अकिञ्चनार्तिमार्जनम्। चिरन्तनोक्तिभाजनम्। चिरन्तनोक्तिभाजनम् चिरन्तनोक्तिभाजनम्। पुरारिपूर्वनन्दनम्। पुरारिपूर्वनन्दनम् पुरारिपूर्वनन्दनम्। सुरारिगर्भचर्वणम्। सुरारिगर्वचर्वणम् सुरारिगर्वचर्वणम्। प्रपञ्चनाशभीषणम्। प्रपञ्चनाशभीषणम् प्रपञ्चनाशभीषणम्। धनञ्जयादिभूषणम्। धनञ्जयादिभूषणम् धनञ्जयादिभूषणम्। कपोलदानवारणम्। कपोलदानवारणम् कपोलदानवारणम्। भजे पुराणवारणम्। भजे पुराणवारणम् भजे पुराणवारणम्। बहु समीचीनं। रमादेवी भगिनी। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनम्। पुरारिपूर्वनन्दनं सुरारिगर्भचर्वणम्। पुरारिपूर्वनन्दनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम्। प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम्। प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम्। प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम्। कपोलदानवारणं भजे पुराणवारणम्। कपोलदानवारणं भजे पुराणवारणम्। कपोलदानवारणं भजे पुराणवारणम्। बहु समीचीनं भगिनि। मालती भगिनी, धन्यवादः। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम्। प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। बहु समीचीनं भगिनी। सुजाता भगिनी। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। बहु समीचीनं भगिनि। नितान्तकान्त। नितान्तकान्त नितान्तकान्त। दन्तकान्ति। दन्तकान्ति दन्तकान्ति। मन्तकान्तकात्मजम्। मन्तकान्तकात्मजम् मन्तकान्तकात्मजम्। अचिन्त्य। अचिन्त्य अचिन्त्य। रूपमन्तहीन। रूपमन्तहीन रूपमन्तहीन। मन्तरायकृन्तनम्। मन्तरायकृन्तनम् मन्तरायकृन्तनम्। हृदन्तरे निरन्तरम्। हृदन्तरे निरन्तरम् हृदन्तरे निरन्तरम्। वसन्तमेव योगिनाम्। वसन्तमेव योगिनाम् वसन्तमेव योगिनाम्। तमेकदन्तमेव तम्। तमेकदन्तमेव तम् तमेकदन्तमेव तम्। विचिन्तयामि सन्ततम्। विचिन्तयामि सन्ततम् विचिन्तयामि सन्ततम्। बहु समीचीनं भगिनि। धन्यवादः। आम्, धन्यवादः। श्लोक नितान्तकान्तदन्तकान्तिं। नितान्तकान्तदन्तकान्तिं नितान्तकान्तदन्तकान्तिं। अन्तकान्तकात्मजम्। Yes. For now we are just splitting it. अन्तकात्मकात्मजम् अन्तकान्तकात्मजम्। अन्तकात्मकात्मजम्। कान्त। अन्तकान्तकात्मजम्। अचिन्त्य रूपमन्तहीनम्। अचिन्त्य रूपमन्तहीनम् अचिन्त्य रूपमन्तहीनम्। अन्तरायकृन्तनम्। अन्तरायकृन्तनम् अन्तरायकृन्तनम्। हृदन्तरे निरन्तरम्। हृदन्तरे निरन्तरम् हृदन्तरे निरन्तरम्। वसन्तमेव योगिनाम्। वसन्तमेव योगिनाम् वसन्तमेव योगिनाम्। तमेकदन्तमेव तम्। तमेकदन्तमेव तम् तमेकदन्तमेव तम्। विचिन्तयामि सन्ततम्। विचिन्तयामि सन्ततम् विचिन्तयामि सन्ततम्। श्रेष्ठम्। अलघु कविता भगिनी। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम्। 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 अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनम्। अचिन्त्यरूपमन्तहीनमन्तरायकृतन्तरम्। कृन्तनम्। कृन्तनम्। अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम्। हृदन्तरे निरन्तरं वसन्तमेव योगिनाम्। हृदन्तरे निरन्तरं वसन्तमेव योगिनाम्। हृदन्तरे निरन्तरं वसन्तमेव योगिनाम्। तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। उत्तमं भगिनि। रमादेवी भगिनी। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम्। हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। उत्तमं भगिनि। स्वर्णलता भगिनी, धन्यवादः। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं। हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। नितान्तकान्तदन्तकान्तिमन्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम्। हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदं तमेव तं विचिन्तयामि सन्ततम्। आम्, उत्तमं भगिनि। प्रीति भगिनी। महागणेश प्रीति भगिनी। सॉरी। महागणेश महागणेश। पञ्चरत्नमादरेण। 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 योन्वहं। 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 प्रजल्पति प्रभातके। प्रजल्पति प्रभातके। प्रजल्पति प्रभातके। हृदि स्मरन् गणेश्वरं। हृदि स्मरन् गणेश्वरं। हृदि स्मरन् गणेश्वरं। हृदि स्मरन्। हृदि स्मरन्। अरोगतामदोषताम्। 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 सुसाहितीं सुपुत्रताम्। सुसाहितीं सुपुत्रताम्। सुसाहितीं सुपुत्रताम्। समाहितायुरष्टभूतिं। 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 अभ्युपैति सोचिरात्। मभ्युपैति सोचिरात् मभ्युपैति सोचिरात्। आम्, सम्यक् भगिनी। Thank you. राणी कन्नन् भगिनी, धन्यवादः। महागणेश पञ्चरत्नमादरेण योन्वहं। नमस्ते भगिनी। महागणेश पञ्चरत्नमादरेण योन्वहम्। महागणेश पञ्चरत्न मातरेण योन्वहम्। प्रजल्पते प्रभातके हृदि स्मरन् गणेश्वरम्। प्रजल्पति प्रपातहे हृदि स्मरन् गणेश्वरम्। प्रजल्पति प्रपातहे हृदि स्मरन् गणेश्वरम्। अरोगतामदोषतां सुसाहितीं सुपुत्रताम्। अरोगतामदोषतां सुसाहितीं सुपुत्रताम्। अरोगतामदोषतां सुसाहितीं सुपुत्रताम्। समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। समाहितायुरष्टभूतिमप्युपैति सोऽसिरात्। समाहितायुरष्टभूतिमप्युपैति सोऽसिरात्। सोचिरात्। सोचिरात्। आम्, उत्तमं भगिनी, धन्यवादः। धन्यवादः। महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पते प्रभातके हृदि स्मरन् गणेश्वरम्। स्वरित। आम्। महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभाकते हृदि स्मरन् गणेश्वरम्। महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभाकते हृदि स्मरन् गणेश्वरन्। प्रभातके। प्रभातके in the second line. आम्, उत्तमम्। अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। अरोगतामदोषितां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। उत्तमं। श्री उमा भगिनी। महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पते प्रभातके हृदि स्मरन् गणेश्वरम्। अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मर गणेश्वरम्। अरोगतामदोषतां सुसाहितीं सुपुत्रतां समूहितायुरष्टभूतिमभ्युपैति सोचिरात्। भगिनी समाहितायु। समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। उत्तमं भगिनी। इति श्रीगणेश पञ्चरत्नस्तोत्रं सम्पूर्णम्। अस्तु, we'll do one parayanam of this. A.V. Jayashree Bhagini. Yes, ma'am. First shloka Bhagini, Mudakarat. मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतं सकं विलासि विलासलोकरक्षकम् अनायकैकनायकं। विनाशितेभ्य दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकं नमामि तं विनायकं। उत्तमं भगिनी। धन्यवादः। धन्यवादः। सुजाता भगिनी। न तेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं न ताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। उत्तमं भगिनी। मालती भगिनी। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। उत्तमं भगिनी। श्रीलता भगिनी। अकिञ्चनातिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। उत्तमं भगिनी। लक्ष्मी भगिनी। निदान्तकान्ततन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं कृदन्तरे निरन्तरं वसन्तमेघयोगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। आं भगिनि, विचिन्तयामि। विचिन्तयामि। विचिन्तयामि सन्ततम्। बहु समीचीनं भगिनी, धन्यवादः। श्लोक। महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहित्यं सुपुत्रतां समाहितायुरष्टभूत भूतिम। Didi, can you please tell? समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। आम्, उत्तमम्। उमा रामाराव भगिनी। Which one, ma'am? मुदाकरातमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते बधैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। उत्तमं भगिनी, धन्यवादः। आम्, धन्यवादः। रमादेवी भगिनी। न तेतरातिभीकरं नवोदितार्कभास्वरं नमस्सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। उत्तमं भगिनी। प्रीति भगिनी। समस्तलोकशङ्करं निरसदैत्यपुञ्जरं दरेतरोदरं वरं वरे भवक्त्रक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम्। Bhagini, in the second line, Vare bhavaktramakaram. Vare bhavaktramakaram. Uttamam Bhagini. Nupur Bhagini. Thank you. धन्यवादः। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिकान्ति। 1 minute. I'll say again. 1 minute. अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। उत्तमं भगिनि। श्रीलता भगिनी, धन्यवादः। You got Srilata? आं भगिनि, आम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपं उत्तमं भगिनि। धन्यवादः। हलो कविता भगिनी, आं धन्यवादः। महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामधोषतां சுசாஹிதீம். அது ஒரு தடவை சொல்றீங்களா பகினி? அது வருமா? अरोगतामदोषतां सुसाहितीं सुपुत्रताम्। अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरुष्टभूति मभ्युपैति सोचिरात्। समाहितायुरष्टभूति। समाहितायुरष्टभूति मभ्युपैति सोचिरात्। आम्, उत्तमं भगिनि। अस्तु।